हरये नमः। गुरुवायूरप्पा चरणं। नारायणाखिलगुरो भगवन् नमस्ते। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्दा गोविन्दा। दशकं 34 श्रीरामचरितम्। राम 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 राम। गीर्वाणैरर्त्यमानगदशमुखनिधनं कोसलेष्वृष्यशृङ्गे पुत्रीयामिष्टिमिष्ट्वा ददुषि दशरथक्ष्माप्लुते पायसाग्र्यं दद्भुक्त्या तत्पुरन्द्रीष्वपि दिसृषु समं जातगर्भासु जातः। रामस्त्वं लक्ष्मणेन स्वयमथ भरतेनापि शत्रुघ्ननाम्ना कोदण्डी कौशिकस्य क्रतुवरमवितुं लक्ष्मणेनानुयातः। यादो बुधादवाचा मुनिगतितमनुध्वन्त्वशान्तात्वकेतः। भ्रूणाद्राणाय बाणैः मुनिवचनबलात् ताडकां पाडयित्वा लब्ध्वास्मादस्त्रजालं मुनिवनमगमो देव सिद्धाश्रमाख्यं। मारीचं द्रावयित्वा मगशिरसि शरैरन्यरक्षांसि निघ्नन् कल्यां कुर्वन्नहल्यां पतिपतरजसा प्राप्य वैदेह गेहं। विन्दानश्चान्त्रचूडं धनुरमणिसुधाम् इन्दिरामेव लब्ध्वा राज्यं प्रादिष्टदास्त्वं त्रिभिरपि च समं भ्रातृवीरैर्सदारैः। आरुन्दाने रुषादे भृगुकुलतिलके सङ्क्रमय्य स्वदेजः। यादे यादोऽस्ययोध्यां सुखमिक निवसन् कान्तया कान्तमूर्ते। शत्रुघ्नेनैकदातो गतवति भरते मातुलस्य दिवासं तादारब्धोऽभिषेकः तव किल विगतः केकयाधीशपुत्र्या। दादोग्ध्यायादुकामः वनमनुजवधू संयुधश्चापधारः। पौराणारुध्यमार्गे गुहनिलयगतः त्वं जडा चीरधारी। नावासन्धीर्य गङ्गा अधिपदवि पुनस्त्वं भरद्वाजमारात् नत्वा तत्त्वाख्यहेतोः अधिसुखमवसः चित्रकूटे गिरीन्द्रे। श्रुत्वा पुत्रार्तिकिन्नं खलु भरतमुखात् स्वर्गयातं स्वधातं तप्तो दद्ध्वाम्पु तस्मै नितदितभरते पादुकां मेदनीं तप्तो दद्ध्वाम्पु तस्मै नितदितभरते पादुकां मेदिनीं च। अत्रिं नद्वाद गत्वा वनमतिविपुलं दण्डकं चण्डकायं हत्वा दैत्यं विराधं सुखतिमगलय चारुभोः शारभङ्गी। नत्वागस्त्यं समस्ताशरनिकरसभद्राकृतिं तापसेभ्यः तत्त्वागस्त्यं समस्ताशरनिकरसभद्राकृतिं तापसेभ्यः। प्रत्यश्रौषीः प्रियैषी तदनु च मुनिना वैष्णवे दिव्यचापे। ब्रह्मास्त्रे चापि तत्ते पतिपितृसुकृतं वीक्ष्य भूयो जडायुं मोदाद्गोता तडान्ते परिरमसि पुरा पञ्चवट्यां वधूढ्या प्राप्तायाः शूर्पणख्याः मदनचलधृतेरर्तनैर्निस्सहात्मा तां सौमित्रौ विसृज्य प्रबलतम रुषादेन निर्लूण नासां दृष्ट्वैनां रुष्टचित्तं करम् अभिपतितं दूषणं च त्रिमूर्तं व्याहिंसीराशरानभ्ययुत समधिकान् दक्षिणात् अक्षदोष्मा सोदर्या प्रोक्तवार्ता विवशदशमुखादिष्टमारीच माया सारङ्गं सारसाक्षा स्पृहितमनुगतभ्रावतीर्पानघातम् सारङ्गं सारसाक्षा स्पृहितम् अनुगतप्रावतीर्पानघातम् तन्मायाक्रान्तनिर्यापितभवदनुजां रावणस्तामकार्षी देनार्तोऽभित्वमन्तः किमपि मुदमदाः तत्त्वदोपायलाभात् भूयस्तन्वीं विचिन्वन् अघृतदशमुखः त्वत्त्वधूमत्वदेनेति उक्त्वा याते जडायौ दिवमदसुकृतः प्राधनो प्रेतकार्यं गृह्णानं तं कभन्तं जगनितशबरीं प्रेक्ष्य बम्पादडे त्वं सम्प्राप्तो वादसूनुं पृशमुदितमनाः पाहि वाताल एष। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।